दीर्घकाल अभाषण अन्तरायानन्तरम् इदानीं संस्कृते पुनः वक्तुम् अवसरः आत्मना मदीयेनैव पुनर्दत्तः मह्यमेव। अतः युष्माकं भाविनिकालवर्तिनां मामकीनां वंशोत्पन्नानां कुलीनानां च पुत्राणां पौत्राणां श्रोत्राह्लादनार्थमिदानीं कथामेकां वच्मि। इयं हि कथा पित्रा रामाभिधानिना मज्जनकेन क्रीते संस्कृत प्रतिसप्ताहक आगन्तरि एकस्मिन् पत्रिणि इयं कथा अपाठि। एकस्मिन् शाखिनि एको वायसो काकः इत्यर्थः। काक एकः मित्रेण साकं मित्रं तु तस्य कोऽपि चटकः, तेन सह तस्मिन् शाखिनि ऊर्ध्वभागे ऊर्ध्वस्थायां शाखायां वसन् काकः प्रतिदिनं चटकेन वृथा आलपञ्च अवासीत्। अतः चटकालापद्वारैव भोजन विसर्जनादि कर्म अपहाय यत् कालः अवशिष्टः तत्कालो यापितः काकेन। कस्मिंश्चित् दिने सः चटकः शाखिनः प्रस्थाय क्वचित् भोजनम् आनेष्यामि इत्युक्त्वा व्यरमत्। किन्तु तस्मिन् दिने निश्यपि अनावृत्तं तं चटकम् अन्वेष्टुम् अक्षमोऽयं काकः अन्धोमयत्वात्। काकः परस्मिंश्च दिने चटकाय प्रत्यपालयत्, किन्तु तस्मिन् अपि दिने सही नैवागमत् पुनः। इत्येवं कतिचन दिनानि अनेकानि तद् चटक प्रत्यावर्तनापेक्षयैव काकेन गमितानि। अथवा काकः अपेक्षामग्नः आसीत्, किन्तु चटकं नैवापश्यत्। चटकाभावे तु शाखिनि यस्मिन् बिले चटको वसत् तस्मिन् बिले तद्बिलस्य रिक्तत्वात् तत्र एकः शशः आगत्य कोऽप्यत्र वसति किम् इति काकम् अपृच्छत्। काकस्तु चटकः सजीवो वा मृतो वा इत्येवं हि जातसंशयः। तदानीम् अज्ञातजीविनः चटकस्य कृते बिलस्य जन आलयत्वान्नृतं वक्तुम् अनिच्छुकः सः अयं बिलस्तु बिलं रिक्तमेव इत्यवदीत्। तच्छ्रुत्वा तस्मात् दिनात् शशोऽपि तत्र वसितुं प्रारभत।
ततः केभ्यश्चन मासेभ्यः परम् अति पीवरः मांसलः सः चटकः प्रत्यागमत्। काकं मिलित्वा अहं कस्यचन कृषिवलस्य क्षेत्रे तन्ज्ञानं विना तत्रैव अहं वसित्वा तस्य अन्नपानादिकम् अभुनजं। तस्मादेव हि हेतोरिदानीम् एवं वृद्धमांसो वर्ते इत्यवदीत्। ततः इल्लल्ल स्नेहितावलोकन मिलन संभाषणात् पश्चात् स्वबिलं प्रवेष्टुमुद्युक्तः सः चटकः तत्र वसन्तं शशं प्रेक्ष्य जातशङ्कः क्रुद्धश्च तं न्यभर्त्सयत्। कोऽयं त्वं मम आलये वससि? मदनुमतिं विना कदात्र प्राविशो मूढत्वम् इत्येवं क्रूरवचसा तद् प्रवेशनविवरणम् अभ्ययुनक्। सोऽपि शशः निदानेनैव प्रत्युवाच, अहो सुहृत् इदं तु बिलं निर्जनम् आसीत् यदाहमत्र समागमम्। अतः त्वन्मित्रमप्यहम् अपृच्छं कोऽप्यत्र निवासी विद्यते किम् इति। तेनैव अस्य बिलस्य निर्जनत्वं निरधारि। तस्मादेव हि कारणादहम् अत्र वसितुं प्रारेभे इति प्रारेभे। किन्तु अस्य क्षमावतो भाषां श्रुत्वापि अशान्तः सः चटकः न त्वयैवं कृतं यत् तन्न न्याय्यं। वयं तु एकं मध्यस्थम् अनुयम्य तस्मात् नीतिं श्रोष्यावः आवाम् इति उवाच। शशोऽपि अयं तु सुवचः उत्तमोद्देशः तदेव क्रियताम्। अतः उभौ शाखिनः प्रस्थाय किञ्चित् दूरम् अगमताम्। ततः शशेन पृच्छ्यत, को हि आवयोर्मध्यस्थो भविष्यति इति। चटकः, मत्परिचितः एकः बिडालो वर्तते। सस्तु पूर्वाश्रमे क्रुद्धो वन्यः बिडालः, परमृगभक्षी कृपणमृगहन्ता चाभूत्। किन्तु इदानीं सः
सन्यासाश्रमं स्वीकृत्य अस्मत्प्रान्तवर्तिन्या नद्या एव तीरे तपन् वर्तते। तपः तपति इति। एतत् श्रुत्वा शङ्कमानश्चटकः किमपि अनुक्त्वैव तेन शङ्कया पीडितः आक्रामत् नदीं प्रति। ततः नदीमनुगन्तारौ तौ तत्तीरं प्राप्य तत्र कस्मिंश्चन परिवृतपादवत्यासने उपविष्टं बिडालम् अपश्यताम्। तस्य कण्ठे तु मणिभिः विरचितैका माला धृता। तस्य निशित नखवन्तौ च करौ कमपि मुद्रं धरन्तावास्ताम्। तथापि तं द्रष्टुम् अनयोः भीतिर्नूनम् अन्वभूयतैव। चटकः अभाषत शशं चटकं प्रत्यभाषत, स्नेहित, यद्यप्ययं तपसो मार्गे प्रवृत्तः तथापि अयं तु वन्यः अस्मादृशानां भोजकः। वयं तु प्रकृत्या तस्य भक्ष्यावेव। अतः नेदम् अस्मत् संपदे भविष्यति, नूनं विपदाग्रस्तौ भविष्यावः अस्य समीपं गतौ चेत्। इदं श्रुत्वा तावता पिहितनेत्री बिडालः तदानीम् अर्धमात्र मुकुलित अक्षिमान् तदानीं सहसा गम्भीरध्वनिना अवादीत्, अस्मिन् लोके निरन्तरं नैकमपि वस्तु वर्तते। सर्वं हीदं लोकस्थं वस्तु क्षणध्वंसी। अतः सर्वैरस्माभिः शान्त्याः एव मार्गः अनुक्रमणीयः। सर्वे हि एकस्मिन् कुटुम्बे वर्तमाना एव। यद्यपि त्वं गगनगामी, अहं तु वनवासी। इदानीं वास्तविकतया वनाश्रमम् अतिक्रम्य इदानीं तुरीयाश्रमेऽपि वर्ते। प्रकृत्यावां हि विभिन्नौ, तथापि सर्वेष्वस्मासु एक एव जीवो वर्तते। एकेनैव परमात्मना वयं पूरिता सर्वे। अतः मास्म भूयतामस्मासु वैरीभावः इत्येवं किमपि उपदेशं ददौ। तच्छ्रुत्वा परिणमित मनाः अयं चटकः शशं प्रति, अहो मदाप्तो हि त्वं, येनाहम् अस्य परमात्मनः सन्निहितो वर्ते इदानीं,
नूनम् अस्मात् न्यायदर्शिना अस्माकं संशयस्य निवृत्तिः स्यात्। पृच्छतं बिडालम् इत्यवादीत्। पृच्छत्वं न पृच्छध्वं बिडालं। बिडालस्तु सादरेण चटकं समवलोकयत्। अक्षिभ्यामेव कस्ते संशयः इत्येवं पृच्छन्निव करुणार्द्रिताभ्याम् अक्षिभ्यां तं चटकम् अपश्यत् बिडालः। चटकस्तु चटकेनैवं व्यज्ञापि स्वामिन् केभ्यश्चन मासेभ्यः पूर्वम् अहं त्वैकं बिले वसन् अभूवम्। यस्मिन्नेव बिले वर्तमानेन मया मद् सुहृदापि काकेन दैनन्दिनसम्भाषणं चाकारि। किन्तु मध्ये काले जातभाग्योऽहं कस्यचन विधातोः महादानशीलस्य कृषकस्य क्षेत्रे अपतं, यस्य अनवरतभोजनादिकं च अलभ्यत। यैरिदम् अहं पुष्टो दृश्यते भवद्भिः। परन्तु यदाहं पुनरागमं तदानीं मामके तस्मिन् बिले अयं शशः वसन् अदृश्यत। अतः एतद् बिलं मयेदं यत् कथितं तस्य वास्तविको निवासी कः, केनात्र वसनीयम् इत्येव अस्माकं संशयः इति श्रद्धया व्यज्ञापयत्। बालौ मम तु कर्णौ जीर्णस्य मे कर्णाविदानीम् अति मन्दौ वर्तेते। अतः यद्भवता कथितं तन्न सम्पूर्णतया श्रुतम्। अतः किञ्चित् समीपे आगत्य मत्कर्णे तद् निवेदय इति अवादीत् बिडालः। इमावपि विश्वसन्तौ बिडाले तत्समीपं गत्वा कण्ठे वर्तमानं कफादिकं च निवार्य इत्येवं शब्देन तत्सर्वं चूर्णीकृत्य तदादाय व्यक्तया वाचा भाषितुं यदा सः चटकः प्रवृत्तः, सहसा विवृत्तनेत्रः रक्ताक्षः अतिजवेन शशस्य कण्ठं गृहीत्वा चटकस्य कण्ठे च स्वीयान् दन्तान् निक्षिप्य एकस्मिन्नेव क्षणे बिडालः इमे द्वावपि सः अमारयत्।
अस्याः कथायाः ग्राह्यवस्तु किम् इति सुलभतया सर्वैरेव अनुमेयं। बालैरपि अस्याः कथायाः नीतिः। केवलं भगवत्सम्बन्धिना वेषेण आच्छादितान् जनान् अनुगम्य न गन्तव्यम्। ये तु वास्तविकतया के वस्तुतः भगवच्चिन्तालीनाः इति ज्ञातुमेव न शक्नुमः। ये तु गार्हस्थ्ये वर्तन्ते तैरपि तादृश्यां दशायां भवितुं शक्यते। अतः कस्य चित्ते किं प्रचलति इति नैव विद्मः। अतः दर्शनमात्रेण न विश्वसनीयः कोऽपि।